आनंद भगवान की। अन्यन्यश्चिन्तयन्तो मां ते जनां पर्युपास्यते तेषां नित्यवियुक्तानां योगक्षेमं वहाम्यहम्। अथाष्टदशोत्सवः। अर्जुन उवाच। संन्यास्य महाभावो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश पृथकेशीनुषु। श्रीभगवानुवाच। काम्यानां कर्मणां न्यासं संन्यासः कर्मयो विदुः सर्वकर्मफलत्यागा प्राहुर्त्यागं विचक्षणः। तत्याजं दोषवदित्तिके कर्म प्राहुर्मनीषिणः यज्ञदान तपः कर्म न त्याज्यामिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि दोषमाद्यग्र त्रिविधा सम्प्रकीर्तितः। यज्ञदान तपः कर्म न त्याज्य कार्यमेव च यज्ञदानं तथश्चैव पावनानि मनीषिणाम्। एतान्यापि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमं। नियतस्य तु संन्यास्य कर्मणा नोपपद्यते मोहतस्य परित्यागा तामस प्रकीर्तयेत्। दुःखमित्येव यत्कर्मः कायाक्लेशभय त्यजेत् सकृत्वा राजसं त्याग नैवं त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्तफलं चैव सत्यागः सात्विको वदाः। न द्वैष्ट्या कुशलं कर्म कुशले चानुसञ्चिते त्यागे सत्त्वसमाविष्टो मेधावी छिन्नसंशया। न हि देवतां शक्या त्यक्तुं कर्मण्यशेषदा यस्तु कर्मफलत्यागी स त्यागीत्याभिधीयते। अनिष्टमिष्टमिश्रं च त्रिविधं कर्मणः फलं भवत्या त्यागिनां प्रीत्या न तु संन्यासं क्वचित्। पञ्चेतानि महाबाहो कारणानि निबोध मे साङ्ख्यकृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथक् विविधाश्च पृथक् चेष्टां दैवं चावत्र पञ्चमम्। शरीरावाङ्मनोर्भिर्यत्कर्मं प्रावृते नरा न्यास्तं वा विपरीतं वा पञ्चेत तस्य हेतवे। तत्रैवं सति कर्तारमात्मानं केवलः तुह्य पश्यत्कृतबुद्धिर्वांसा पश्यति दुर्मतिः। यस्य नाङ्कृतो भावो बुद्धिर्यस्य न लिप्यते। हत्वापि च इमं लोकान् हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधं कर्मचोदना करणं कर्म कर्तेति त्रिविधा कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिविधं गुणभेदता उच्यते गुणसङ्ख्यानं यथा च्युतन्यपि। सर्वभूतेषु यो येनैकं भावमप्यमधीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विदिक्षात्मकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्विदान् वेति सर्वेषु भूतेषु तज्ज्ञानं विधिराजसम्। यत्तु कृत्स्नवदेकस्मिन् कार्ये शक्तमये हेतुम् अतत्त्वानल्पं च तत्तामो समुदाहृतं नियतं सङ्ग्रहितम् आरोग्यं प्रेषितं कृतम् अफलाप्रेक्षणा कर्म यत्तत्सात्विकमुच्यते। यस्तु कामेप्सुना कर्म शृङ्गारेण वा पुनः क्रियते बहुलायासं तद्राजसमुद्धृताम्। अनुबन्धं क्षयं हिंसां मनवीक्षं च पौरुषं। मोहदारभ्यते कर्म यतस्तसमुच्यते। मुक्तसङ्गोऽनुवादिश्याधृत्या स समन्वितां सिद्धसिद्धयो निर्विकारं कर्तुं सात्विक उच्यते। रागी कर्मफलाप्रेषुर्लुब्धो हिंसात्मको शुचि हर्षशोकान्वितो कर्ता राजस प्रकीर्तितः। अयुक्ता प्राकृतस्तब्धा सटो नैष्कृति कोलशः विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धिर्भेदं धृतेश्चैव गुणास्त्रिविधं शृणु प्रोच्यमानविशेषेण पृथक्त्वेन धनञ्जयः। प्रवृत्तिं च निवृत्तिं च कार्याकार्ये वयावहि बन्धं मोक्षं च या वेति बुद्धिः सा पार्थ सात्विकी। या धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसावृतं सर्वतान् विपरीतांश्च बुद्धिर्सा पार्थ तामसी। धृत्या या धार्यते मना प्राणेन्द्रियक्रिया योगेनाभ्यभिचारिण्यो धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान् धृत्या धारयेदर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी। यया स्वप्नभयं शोकं विषादं मदमेव च न विमुच्यते दुर्मेधा धृतिः सा पार्थ तामसी। सुखं सुखं त्वदानि त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र सुखान्तं च निगच्छति। यदग्रे विषान्मिव परिणामे मृतोपमा तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिः प्रसादजम्। विषेन्द्रियसंयोगाद्यत् तदग्रे मृतोपमा परिणामे विषमिवं तत्सुखं राजसस्मृतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मना निद्रालस्य प्रमादोत्थं तत्तामस समुदाहृतं। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिर्जैर्मुक्तं यदिभिः स्यात्त्रिभिर्गुणैर्ब्राह्मणा क्षत्रिया विशां शूद्राणां च परं तप कर्माणि प्रविभक्तानि स्वभाव प्रवरेर्गुणैः शमो दमस्तपः शौचं शान्तिराजर्वमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम्। सौरं तेजो धृतिर्दाक्ष्यां युद्धे चाप्याप्य पलायनं दानमीश्वरभावश्च क्षत्रं कर्म स्वभावजं। कृषिगौराक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मककर्मं शूद्रस्यापि स्वभावजः। स्वे स्वे कर्माण्यविरता संसिद्धिर्लभते नरैः स्वकर्मनियता सिद्धिः यथा विद्यते तच्छृणु। यदा प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। श्रेयान् स्वधर्मो विगुणो परधर्मस्त्वनुतिष्ठतात् स्वभावान्वितं कर्म कुर्वन्नाप्नोति किल्बिषम्। सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भ हि दोषेण धूमेनाग्निरिवावृतः। अशक्त बुद्धि सर्वत्राजितात्मा विगतस्प्रिय नैष्कर्म सिद्धिं परमां संन्यासेन अधिगच्छति। सिद्धो प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे। समासेनैव कौन्तेय निष्ठं ज्ञानस्य यः परः। बुद्ध्या विशुद्धयुक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयांस्त्यक्त्वा रागद्वेषी विदुष्य च विव्यक्तसेवी लघ्वासी यत्वाक् यमानसौ ध्यानयोगपरो नित्यं वैराग्यं सोपाश्रितः। अहङ्कारबलं दर्पं कामं क्रोधं परिग्रहं विमुच्यं निर्ममं शान्तो ब्रह्मभूयाय कल्पते। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समं सर्वेषु भूतेषु मदभक्तिः लभते परां। भक्त्या माभिजानाति यावान्याच्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशति तदनन्तरं। सर्वकर्माण्यापि सदा कुर्वाणो मद व्यपाश्रयं मत् प्रसादात् दवाप्नोति शाश्वतं पदमव्ययम्। चेत्सा सर्वकर्माणि मयि सन्न्यास्य मत्परा बुद्धियोगमुपाश्रित्य मच्चित्ता सतं भवः। मच्चित्ता सर्वदुर्गाणि मत्प्रसादात् तरिष्यति अत चेत्त्वमहङ्कारान् श्रोष्यसि विनङ्क्षसि। यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैषा व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यसि। स्वभावेन कौन्तेय निबद्धा स्वेन कर्मणा कर्तुं नेच्छसि ये योन्मोहात् करिष्यावशोऽपि तत्। ईश्वरं सर्वभूतानां हृदि देशार्जुनस्तिष्ठति भ्रामय सर्वभूतानि यन्त्रारूढानि माया तमेव शरणं गच्छ सर्वभावेन भारत। तस्मात् तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। इति ते ज्ञानमाख्यातं गुह्यगुह्यगतरं मया विमर्शे तद्दोषेण यथेच्छसि तथा कुरु। सर्वगोतमं भूया शृणु मे परमं वचः इष्टोऽसि मे दिष्टुमिति ततो वक्ष्यामि ते हितं। मन्मना भव मद्भक्तो मद्यासी मां नमस्कुरु मामवेशसि सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मां शुचः। इदं ते नादपातकाय न भक्ताय कदाचने न शुश्रूषे वाच्यं न मां योऽभ्यभिषूयति। या इमं परमं गुह्यं मद्भक्तिः विदास्यति मयि भक्तिमयीं परां कृत्वा मवैष्याच संशयः। न च तस्मान् मनुष्येषु कच्चिन्मे प्रियकृतं भविता न च मे तस्मादन्यो प्रियतरो भुवि। अद्देश्यते च या इमां धर्म्यो संवादमावयो ज्ञानयज्ञेन तेनाहं निष्ठं स्यामिति ते मतिः। श्रद्धावान् च सूर्यस्य श्रेयान् यो नरा सोऽपि मुक्त्वा शुभालोकान् प्राप्नुयात् पुण्यकर्मणां। कचिदात्तेन श्रुतं पार्थ त्वयैकाग्रेण चेतसा कश्चित् ज्ञान सम्मोह प्रणष्टे धनञ्जयः। अर्जुनो वाचः। ये लीजिए, हम अर्जुन बनकर भगवान से प्रार्थना करें। ॐ नष्टो मोह स्मृतिर्लब्धा त्वत्प्रसादान्मयच्युता स्तुतोऽस्मि गतसन्देहो करिष्ये वचनं तव। हे अखिल कोटि ब्रह्मांड नायक, मेरा मोह अज्ञान अंधकार सारा नष्ट हो गया है। स्मृतिर्लब्धो त्वत्प्रसादान्मयच्युतः, मुझे स्मृति जो मैं भूल चुका था, जो मैं अज्ञान में गोते खा रहा था, अब मैं प्रकाशवान हो गया। अब मुझे स्मृति हो गई, ज्ञान हो गया कि सब कुछ आप ही हैं। गत संदेह हो, जो मेरा संदेह था वो सब चला गया। संजय उवाच इत्ययं वासुदेवस्य पार्थस्य च महात्मना संवादमिमं सौसमद्भुतं रोमहर्षणः। व्यासप्रसादाच्युतर्व नेतद्दुर्गुह्यमय्यं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयत् स्वयं। राजन, संस्मृत्या संस्मृत्या संवादामिमद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुर्। तच्च संस्मृत्य संस्मृत्या रूपमत्याद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरा तत्र श्रीविजयो भूतिर्धुर्वा नीतिर्मतिर्ममः। तो हमारा अज्ञान मिट जाना चाहिए, जैसे अर्जुन का अज्ञान मिट गया और भगवान की शरणागति हो गया। अब संजय भी यह सब कथानक बता रहे हैं धृतराष्ट्र को। तो धृतराष्ट्र की जो बुद्धि है उसमें भी अभी निर्मलता नहीं आई। अगर इतना सुनने के बाद में अगर भी धृतराष्ट्र में भी सद्बुद्धि आ जाती तो हो सकता था संभवतः वह महाभारत टल जाता, लेकिन कोई से जो राम रच राखा का कर तर्क बढ़ावे साखा। इसलिए न तो दुर्योधन की बुद्धि में आया न धृतराष्ट्र की बुद्धि में आया, क्योंकि ये सब माया से कलुषित है, माया के वशीभूत है। तो हमें माया से ज़्यादा मोह नहीं करना चाहिए। हमें मायापति जो जगदीश्वर हैं, भगवान हैं, उनसे प्रीति रखनी चाहिए, उनसे संबंध बनाना चाहिए। और उनसे अगर हमारा संबंध बन गया तो आप हम सब ही इस जगत में महाभारत लड़ रहे हैं, सभी संग्राम कर रहे हैं, सभी परिश्रम कर रहे हैं। तो हमारे जीवन रूपी महाभारत में हमारे भगवान नारायण होंगे तो हमें अवश्य जीवन की सफलता विजय प्राप्त होगी। यत्र योगेश्वरा कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्ममः। ध्रुवम निश्चितम, जहाँ भगवान होते हैं, जहाँ भगवान का सानिध्य प्राप्त होता है भक्तों को, उन भक्तों का सदैव विजय प्राप्त होती है। ऐसे अखिल कोटि ब्रह्मांड नायक जय अनंता जगदीश्वर भगवान नारायण के श्री चरणों में हम प्रणाम करते हैं। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे मोक्ष संन्यास योग नामाष्टोदशोत्सवः। नारायण प्रणमस्तु। बोले नारायण भगवान की जय। सत्य सनातन धर्म की।